अथ 15अधिकशततमः सर्गः। ताम् तु पार्श्वे स्थिताम् प्रह्वाम् रामः सम्प्रेक्ष्य मैथिलीम् हृदयान्तर्गतम् भावम् व्याहर्तुमुपचक्रमे। एषासि निर्जिता भद्रे शत्रुम् जित्वा रणाजिरे पौरुषाद्यदनुष्ठेयम् मयैतदुपपादितम्। गतोऽस्म्यन्तममर्षस्य दर्शना सम्प्रमार्जिता अवमानश्च शत्रुश्च युगपन्निहतौ मया। अद्य मे पौरुषम् दृष्टमद्य मे सफलः श्रमः। अद्य तीर्णप्रतिज्ञोऽहम् प्रभवाम्यद्य चात्मनः। या त्वम् विरहिता नीता चलचित्तेन रक्षसा दैवसम्पादितो दोषो मानुषेण मया जितः। सम्प्राप्तमवमानम् यस्तेजसा न प्रमार्जति कस्तस्य पौरुषेणार्थो महताप्यल्पचेतसः। लङ्घनम् च समुद्रस्य लङ्कायाश्चापि मर्दनम् सफलम् तस्य च श्लाघ्यमद्य कर्म हनूमतः। युद्धे विक्रमतश्चैव हितम् मन्त्रयतस्तथा सुग्रीवस्य ससैन्यस्य सफलोऽद्य परिश्रमः। विभीषणस्य च तथा सफलोऽद्य परिश्रमः। विगुणम् भ्रातरम् त्यक्त्वा यो माम् स्वयमुपस्थितः। इत्येवम् वदतः श्रुत्वा सीता रामस्य तद्वचः मृगीवोत्फुल्लनयना बभूवाश्रुपरिप्लुता। पश्यतस्ताम् तु रामस्य समीपे हृदयप्रिया जनवादभयाद्राज्ञो बभूव हृदयम् द्विधा। सीतामुत्पलपत्राक्षीम् नीलकिञ्चितमूर्धजाम् अवदद्वैवरारोहाम् मध्ये वानररक्षसाम्। यत्कर्तव्यम् मनुष्येण दर्शनाम् प्रतिमार्जता तत्कृतम् रावणम् हत्वा मयेदम् मानकाङ्क्षिणा। निर्जिता जीवलोकस्य तपसा भावितात्मना अगस्त्येन दुराधर्षा मुनिना दक्षिणे वदिक्। विदितश्चास्तु भद्रन्ते योऽयम् रणपरिश्रमः। सुतीर्णः सुहृदाम् वीर्यान्न त्वदर्थम् मया कृतः। रक्षता तु मया वृत्तमपवादम् च सर्वतः। प्रख्यातस्यात्मवंशस्य न्यङ्गम् च परिमार्जता। प्राप्तचारित्रसन्देहा मम प्रतिमुखे स्थिता। दीपो नेत्रातुरस्येव प्रतिकूलासि मे दृढा। तद्गच्छत्वानुजानेद्य यथेष्टम् जनकात्मजे। एतादश दिशो भद्रे कार्यमस्ति न मे त्वया। कः पुमांस्तु कुले जातस्त्रियम् परगृहोषिता। तेजस्वी पुनरादद्यात् सुहृल्लोभेन चेतसा। रावणाङ्कपरिक्लिष्टाम् दुष्टाम् दुष्टेन चक्षुषा। कथम् त्वाम् पुनरादद्याम् कुलम् व्यपदिशन्महत्। यदर्थम् निर्जिता मे त्वम् सोऽयमासादितो मया। नास्ति मे त्वय्यभिष्वङ्गो यथेष्टम् गम्यतामिति। तदद्य व्याहृतम् भद्रे मयैतत्कृतबुद्धिना। लक्ष्मणेवाथ भरते कुरु बुद्धिम् यथा सुखम्। शत्रुघ्नेवाथ सुग्रीवे राक्षसे वा विभीषणे। निवेशय मनः सीते यथा वा सुखमात्मना। न हि त्वाम् रावणो दृष्ट्वा दिव्यरूपाम् मनोरमाम् मर्षयेत चिरम् सीते स्वगृहे पर्यवस्थिता। ततः प्रियार्हः श्रवणा तदप्रियम् प्रियादुपश्रुत्य चिरस्य मानिनी। मुमोच बाष्पम् रुदती तदा भृशम् गजेन्द्रहस्ताभिहतेव वल्लरी। इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये युद्धकाण्डे 15अधिकशततमः सर्गः।